दारिद्रदहन शिवस्तोत्रम् विश्वेश्वराय नरकारणवतारणाय कर्णामृताय शशिशेखरधारणाय धारणाय जटाधराय दारिद्र्यदुखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दहनाय नमः शिवाय भक्तिप्रियाय भवरोगभयापहाय उग्राय दुर्ग भवसागरतारणाय ज्योतिर्मयाय गुणनामसुनृत्यकाय दहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय पाद मञ्जीरपादयुगलाय जटाधराय दहनाय नमः शिवाय पञ्चाननाय फणिराजविभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय पूजिताय, नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र दुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नरकारणवतारणाय पुण्येषु भरिताय सुरर्चिताय दारिद्रदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वराय दहनाय नमः शिवाय